स्वाहा माधवाय स्वाहा गोविन्दाय नमः। आचम्य केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। शङ्कर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। निरुद्धाय नमः। पुरुषोत्तमाय नमः। अधोक्षजाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। శ్రీకృష్ణపరబ్రహ్మణే నమో నమః. అక్షంతలు వాసన చూసి వెనక్కి వెళ్ళి ఉత్తిష్టంతు భూతపిశాచాః యతే భూమిభారకాः యతేషాం అవిరోధైనా బ్రహ్మకర్మ సమారభే దేవి గాయత్రీ ఛంద ప్రాణాయామ వినియోగः. ఓం భూః ఓం భువः ఓం సువः ఓం మహः ఓం జనः ఓం సవः ఓం సత్యం ఓం తస్సర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపో జ్యోతిరస అమృతం బ్రహ్మ భూర్భువస్సులో మనసులో మమ అనుకోండి. యజమానస్యోపాత్తమస్తదక్షయ ద్వారా परमेश्वरमुद्दिश्य परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभनमुहूर्ते श्रीमहाविष्णोः आज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः तदीपदार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे नागलाम्बिकादेवी समेत श्रीनागलिङ्गेश्वरस्वाమి देवालयसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्य श्री क्रोधिनाम संवत्सरे दक्षिणायने हेमन्त ऋतौ पुष्यमासे शुक्लपक्षे पौर्णम्यां इन्दुवासरे आरुद्रानक्षत्रे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः यजमानस्य गोत्रोद्भवस्य नामधेयस्य।